श्री इन्दुमौरीस्मरणस्तोत्रं पठिस्तुनवा बालसुब्रह्मण्यं कलवलपल्लि कलयकलाविप्रवरं कलयानि सारथीथितेः शीर्षं सततम् अलङ्कुर्वाणप्रणतावनदीक्षयक्षराजसखा ख कान्तागेन्द्रसुतायाः कान्तागेन्द्रसुतायाः स्यान्ताहङ्कारचिञ्चचिद्रूप कान्तारखेलनरुचि स्यान्तान्तःकरणं दीनमव सिंभो द्राक्षायणी मनोम्बुजभानो वीक्षाविती न विनतेष्टः द्राक्षामधुरिमदभरशिक्षाकर्त्रीं प्रदेहि भमवाचं पारदसमानवर्णो नीरतनीलाकाशदिव्यगलदेशः पादनतदेव सङ्घः पशुमनिशं पातु माणि सः भव शम्भो सुमेद्य करुणाब्धे चिरतरमिह वासं कुरु जगतीं रक्षन् प्रबोतनानेन यच्छाधिपसखमनिशं रक्षाचतुरं समस्तलोकानां समस्तलोकाना वीक्षादापितकवितं दाक्षायण्याः पतिं नोमि यमनियमनिरतलभ्यं रमणीयपदसरोजं समनाहितमाश्रये सततं यमि हृन्मानसहं सं सिमिताघौघं प्रणाममात्रेण अमितायुः प्रदपूजं कमितारं नौमि शीलतनयाय ുമൂളേ മാനവവവരുണ്യ തവസ്മരണം തഗദിളം കോ നൂതേ സുരാര്യതുല്യം